श्री स्वामी समर्थ। जय जय स्वामी समर्थ। कार्तिकी एकादशीच्या दिवशी श्री विठ्ठल मंत्राचं पठन श्रवण अवश्य करा। श्रीवत्सं धारयन् वक्षे मुक्ता माला षडाक्षरम्। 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 श्रीवत्सं धारयन् वक्षे मुक्ता माला षडाक्षरम्।